ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैष शिवतमा शिवं बभूव ते तनुः शिवा सरव्याया तव तया न रुद्रमडय या ते रुद्रशिव तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्ताभिचागचिः यामशं गिरिशन्तहस्ते बिभर्षस्तवे शिवान् गिरित्रतान् कुरु माहि गुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिसाक्षायदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमनामसते अद्य बोधदति वक्ता प्रथमो देव्योऽभिषक अहेकश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः असौ व्यस्ताम्रो अरुणौत बभ्रुषु मङ्गलः ये चेमागं रुद्र अभितो दिक्षु श्रिता सहस्रशवीशागुं वेदहीमहे असौ व्योवसर्पति नीलग्रीभो विलोकितः उतैनं गोपा अदृशन्नदृशन्नुतार्यः उतैनं विश्वभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेरुचे अतो ये अस्य सत्त्वानां देभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो याज्ञयोज्यां याश्च ते अस्त ईशवः पराता भगवोऽप अवदत्य धनुस्त्वगुं सहस्राक्षशते शुचे निशीलशल्या नामुका शिवो नः शुमना भव निर्जन्तनुस्कभर्तिनो विशल्यो बाणवागं वद अनेशन्नशेषभापुरस्य निषङ्गतिः यास्ते तिर्मीदुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परेर्भुजे नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यभागवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो तस्मिञ्चराय तुषीमते पत्तीनां पतये नमो नमो बब्लुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य एत्यै जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमो सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवृस्कृतय औषधीनां पतये नमो नमो कृष्णवीताय दावति सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो रघुबाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिनैषुधिमते तस्कराणां पतये नमो नमो निषङ्गिनैषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूणां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमो शिखाविभ्यो जिगाहुं रद्भ्यमुष्णदां पतये नमो नमो नमस्यद्भ्यो विद्येभ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः नमः शिखभ्यो शिखाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो नमो नमस्यद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमो उष्णीशिले गिरिचराय कुलुञ्चानां पतये नमो नमो
विषुमद्भ्यो धन्वावेभ्यश्च वो नमो नमः तन्वानेभ्यः पतितदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशजद्भ्यश्च वो नमो नमः स्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यश्चाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो श्वपदेभ्यश्च वो नमः नमः आव्यादिनीभ्यो विविध्यन्ति भ्यश्च वो नमो नमो गणाभ्यस्त्रिकुमतेभ्यश्च वो नमो नमः गृक्षेभ्यो गृक्षपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्यातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः चुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतेभ्यश्च वो नमो नमः सेनाभ्यसेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुमद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयभ्यश्वनेभ्यश्च वो नमो नमः मृगयुभ्यश्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपतेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कबर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च सदधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो शिपिविष्टाय च नमो दुन्दुभ्याय च गणन्याय च नमो दृशवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषाङ्गिने च श्रुतिमते च नमः तीक्ष्णे स्वेशजायुतिरे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूराय च सहस्याय च नमः नाद्याय च वैसन्ताय च नमः कूप्याय च वट्टाय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युद्याय च नमः ईग्राय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वासुभाय च नमो सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च अनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्य नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः शीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः षष्पाय च गेण्याय च नमः सिकत्याय च प्रवाह्याय च नमो हिरण्याय च प्रपत्याय च नमः किगुंसिलाय च शयनाय च नमः कबर्तिने च पुलस्तये च नमः गोष्ठाय च गृह्याय च नमः कल्पाय च ग्रेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमः हाद्याय च निवेश्याय च नमो पागुंसव्याय च रजस्याय च नमः शुक्राय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सौम्याय च नमो पर्ण्याय च पर्णसद्याय च नमः पगुरमाणाय च विघ्नते च नमः आख्यितते च प्रख्यितते च नमो वक्किलिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः नरातेभ्यो नमः आयीवत्केभ्यः ग्रापे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मायोमो येषा किञ्चनाममद या ते रुद्रशिवा धनो शिवा विश्वागभेषजी शिवा रुद्रस्य भेषजी दया नामर्जीवसे मागुं रुद्राय तपसे कवर्धिने शेद्वीराय प्रभरामगे मतिं
यच्चञ्चयोश्च मनुरायजे पिता ददस्य मदवरुद्रप्रणीतौ मानो महार्द उतमानो अर्भगमानमुच्चन्दमुदमानमुक्षितम् मानो वदी पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोगे तनये मान आयुषमान गोषमान अश्वेशरीर्षा वीरान्मानो रुद्रभामिदो वदीरविश्वन्धो नमसा विदेमदे आरात्ते घोक्नौत पूरुषग्नेशयद्वीराय सुं नमस्मे ते अस्तु रक्षा च नो अति च देव बृह्यता च न शर्म यज्जद्विपुर्या सुगुश्रुतं कर्तसतं युवानं मृगन्न भीममुपात्नुमुग्रम् आरात्ते गोक्नौत पूरुषग्नेशयद्वीराय सं नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रोह्यता च न शर्म यज्जद्विपुर्या सुविश्रुतं गर्दसतं युवानं मृगन्न भीममुपात्नुमुग्लम् विराजरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः परिणो रुद्रस्येतृर्विनक्तु परित्वेषस्य धर्मतिरथायोः अवस्थिरामगवद्भिस्तनुष्वमेध्वस्तोकाय तनयाय मृडया मे दुष्टमशिवदमशिवो नः सुमना भव परमे वृक्षायुधं विदाय कृत्तिं वसारमाचर पिनाकं बिभ्रतकहि विकिरितविलोकित नमस्ते अस्तु भगवः यास्ते सहस्रगुं वेतयोन्यं स निवपन्तु ताः सहस्राणि सहस्रतो बाकुवोस्तव एतया तासामीशानि भगवः पराचीनामुखोगिति सहस्राणि सहस्रतो ये रुद्रा अधिभौम्याः तेषागं सहस्रयोजने पतन्मानि तन्मसि अस्मिन् महत्यर्णवेन्दरिक्षेन् भवा अधि नीलग्रीवाशिदिगण्टाः सर्वा अधश्चमाचराः नीलग्रीवाशिदिगण्टा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु शश्विञ्चर नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखाशक्कवर्तिनः ये अन्येषु विवदन्ति पात्रेषु प्रबुधो जनान् ये पदाम्बनि रक्षय अहिलवृताय व्युतः ये तीर्थानि प्रचरन्ति शिखावन्तो निषङ्गिणः न ये तावन्तस्य भूयागुं द्रष्टदिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षं ये दिवि येषान्नं वातो देभ्यो दश प्राची दश दक्षिणा दश प्रदीची दश उदीची दश नमस्ते मृड दन्तु तेयं दुष्मो यश्च नो द्वे स्थितं भोजं ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योन्मुक्षीयमामृतात् श्रीगुरुभ्यो नमः।